जय श्रीमन्नारायण फस्ट तेलुगु अंड देन इन इंग्लीश वाल्मीकि रामायण बालकांड याबाई ऐदव सर्ग विश्वामित्रुडु वेल्ली परमशिवुडि कोसमनी तपस्सु चेसी परमशिवुडि द्वारा दिव्यमैनटुवंटि अस्त्रमुलनि संपादिंचटं गुरिंचि इंदुलो चेप्तू उन्नारु। इन वाल्मीकि रामायण बालकांड 55th सर्ग Vishwamitra went to do tapasya for Paramashiva and got so many powerful astras with the blessings of Paramashiva. That is what is explained in this chapter. Om Asmat Gurubhyo Namaha. Om Sri Raghunandana Parabrahmane Namaha. Srimad Ramayane Balakande Panchapanchasasargah. आपदाम बहर्तारं दातारं सर्वसंपदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं। धर्मात्मा सत्यसंधश्च रामो दासरथिर्यदि पौरुषे चाप्रतिद्वन्द्वः सदैनं जहिरावणिं। ततस्तानाकुलान् दृष्ट्वा विश्वामित्रास्त्रमोहितान् वसिष्ठोचोदयं वसिष्ठो वसिष्ठश्चोदयामास कामधुक्सुजयो गतः। ततस्तानाकुलान् दृष्ट्वा विश्वामित्रास्त्रमोहितान् वसिष्ठोश्चोदयामास कामधुक्सुजयो गतः। तस्याहुं भारवाज्जाताः काम्भोजा रविसन्निभाः ऊधसस्वध संजाताः पप्लवाश्चस्त्रपाणयः। योनिदेशाच्चयवनाश कृदेशाच्चकास्तथा रोमकूपेषु च म्लेच्छाहारीताः किरातकाः। तैस्तैः निषूदितं सर्वं विश्वामित्रस्य तक्षणात् सपदातिगजं साश्वं सरथं रघुनन्दन। दृष्ट्वा निषूदितं सैन्यं वसिष्ठेन महात्मना विश्वामित्रसुतानां च शतं नानाविधायुधा। अभ्यधावत्सु संक्रुद्धं वसिष्ठं जपताम्बरं मुङ्कारेणैव तान् सर्वान् ददाह भगवान् ऋषिः। ते सास्वरथत्पादाताः वसिष्ठेन महात्मना भस्मीकृता मुहूर्तेन विश्वामित्रसुतास्तदा। दृष्ट्वा विनाशितान् पुत्रान् बलं च सुमहायसाः सव्रीडश्चिन्तयाविष्टो विश्वामित्रो भवत्तदा। समुद्रैव निर्वेगो भग्नदंष्ट्रैवो रगः उपरक्तैवादित्यः सद्यो निष्प्रभतां गतः। हतपुत्रबलो दीनो लूनपुक्ष इव ध्वज लूनपक्ष इव द्विजः। हतदर्पो हतोत्साहो निर्वेदं समपद्यत। सपुत्रमेकं राज्याय पालयेत् नियुज्य च पृथिवीं क्षत्रधर्मेण वनमेवान्वपद्यत। स गत्वा हिमवत्पार्श्वं किन्नरो रगसेवितम् महादेव प्रसादार्थं तपस्तेपे महातपाः। केनचित् वधकालेन देवेशो वृषभध्वजः दर्शयामास वरदो विश्वामित्रं महाबलं। किमर्थं तप्यसे राजन् ब्रूहियते विवक्षितं वरदोऽस्मि वरे वरो यस्ते काङ्क्षितः सोऽभिधीयताम्। एवमुक्तस्तु देवेन विश्वामित्रो महातपाः प्रणिपत्य महादेवं इदं वचनमब्रवीत्। यदि तुष्टो महादेव धनुर्वेदो ममानघ साङ्गोपाङ्गोनिषदः सलहस्य प्रदीयतां। यानि देवेषु चास्त्राणि दानवेषु महर्षिषु गन्धर्वयक्षरक्षस्सु रक्षस्सु प्रतिभान्तु ममानघ। तव प्रसादाद्भवतु देवदेव ममेप्सितम्। एवमस्त्विति देवेशो वाक्यमुक्त्वा गतस्तदा। प्राप्य चास्त्राणि राजर्षि विश्वामित्राजर्षिः विश्वामित्रो महाबलः दर्पेण महता युक्तो दर्पपूर्णो भवत्तदा। विवर्धमानो वीर्येण समुद्र इव पर्वणि हतमेव तदा मेने वसिष्ठं ऋषिसत्तमं। ततो गत्वाश्रमपदं मुमोचास्त्राणि पार्थिवः यैस्तस्तपोवनं सर्वं निर्धग्धं चास्त्रतेजसा। उदीर्यमाणमस्त्रं तद्विश्वामित्रस्य धीमतः दृष्ट्वा विप्रदृताः सर्वे मुनयः सतसो दिशः। वसिष्ठस्य च ये शिष्याः तथैव मृगपक्षिणः विद्रवन्ति भयाद्भीता नानादिभ्यः सहस्रशः। वसिष्ठस्याश्रमपदं शून्यमासीन्महात्मनः मुहूर्तविवणिश्शब्दीमासीदीर्णसन्निभं। वदतो नैव
वदतो वै वसिष्ठस्यामाभैरिति मुहुर्मुहुः नाशयाम्यद्यगाधेयं नीहारमिव भास्करः एवमुक्त्वा महातेजा वसिष्ठो जपताम्बरः विश्वामित्रं तदा वाक्यं सरोषमिदमब्रवीत् आश्रमं चिरसंवृद्धं यद्विनाशि तवार्हसि दुराचारोऽसि तन्मूढ तस्मात् त्वं न भविष्यसि इत्युक्त्वा परमक्रुद्धो दण्डमुद्यम्य मदसत्वरः विधूममिव कालाग्निं यमदण्डमिवापरम् इत्युक्त्वा परमक्रुद्धो दण्डमुद्यम्य सत्वरः विधूममिव कालाग्निं यमदण्डमिवापरम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीयादिकाव्ये बालकाण्डे पञ्चपञ्चाशः सर्गः आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं धर्मात्मा सत्यसन्धश्च रामो दाशरथिर्यदि पौरुषे च प्रतिद्वन्द्वः शरैनं जहि रावणिम् ॐ श्रीरघुनन्दन परब्रह्मणे नमः ॐ अस्मद्गुरुभ्यो नमः जय श्रीमन्नारायण।